श्रीगुरुभ्यो नमः। ॐ श्रीमद्भगवद्गीता अथ गीतामाहात्म्यं मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलनाशनं। गीतामाश्रित्य बहवः भूभुजो जनकादयः निर्धूतकल्मषालोके गीतायाताः परं पदम्। ते शृण्वन्ति पठन्त्येव गीताशास्त्रमहर्निशम्। न ते वै मानुषा ज्ञेया देवा एव न संशयः। ज्ञानाज्ञानाकृतं नित्यम् इन्द्रियैर्जनितं च यत् तत्सर्वं नाशमायाति गीतापाठेन तत्क्षणम्। धिक्तस्य ज्ञानमाचारं व्रतं चेष्टां तपो यशः। गीतार्थपठनं नास्ति नादमस्तत्परो जनः। संसारसागरं घोरं तर्तुमिच्छति यो जनः। गीतानावं समारुह्य पारं याति सुखेन सह। गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृत्तापाठो भवेत् तस्य श्रम एव ह्यदाहृतः। एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। सूत उवाच महात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं। गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत् इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम्। श्रीगुरुभ्यो नमः।